जानकीकान्तस्मरणं जय जय राम राम। सद्गुरु विठलदास महाराज की जय। आंजनेय मूर्ति की जय। अथ तृतीयः सर्गः। सलम्बशिखरे लम्बे लम्बतो यदसन्निभे सत्त्वमास्थाय मेधावी हनुमान् मारुतात्मजः। निशिलङ्कां महासत्त्वः विवेशकपिकुञ्जरः। रम्यकाननतो याढ्यां पुरीं रावणपालितां शारदाम्बुधरप्रख्यैः भवनैरुपशोभितां सागरोपमनिर्घोषां सागरानिलसेवितां सुपुष्टबलसंगुप्तां यथैव विटपावतीं चारुतोरणनिर्यूहां पाण्डरद्वारतोरणां भुजगाचरितां गुप्तां शुभां भोगवतीमिव। तां सविद्युद्घनाकीर्णां ज्योतिर्गणनिषेवितां मन्दमारुतसञ्चारां यथा चाप्यमरावतीं शातकुम्भेन महता प्राकारेणाभिसंवृतां किङ्किणीजालघोषाभिः पताकाभिरलङ्कृताम् आसाद्य सहसा हृष्टः प्राकारमभिपेदिवान् विस्मयाविष्टहृदयः पुरीमालोक्य सर्वतः। जाम्बूनदमयैर्द्वारैः वैदूर्यकृतवेदिकैः वज्रस्फटिकमुक्ताभिः मणिकुट्टिमभूषितैः तप्तहाटकनिर्यूहैः राजतामलपाण्डरैः वैदूर्यतलसोपानैः स्फाटिकान्तरपांसुभिः चारुसञ्जवनोपेतैः खमिव उत्पतितैः शुभैः क्रौञ्चबर्हिणसंघुष्टैः राजहंसनिषेवितैः तूर्याभरणनिर्घोषैः सर्वतः प्रतिनादितां वस्वोकसाराप्रतिमां समीक्ष्य नगरीं ततः खमिव उत्पतितां लङ्कां जहर्ष हनुमान् कपिः। तां समीक्ष्य पुरीं लङ्कां राक्षसाधिपतेः शुभाम् अनुत्तमां वृद्धिमतीं चिन्तयामास वीर्यवान्। नेयमन्येन नगरी शक्या दर्शयितुं बलात् रक्षिता रावणबलैः उद्यतायुधधारिभिः कुमुदाङ्गदयोर्वापि सुषेणस्य महाकपेः। प्रसिद्धेयं भवेद्भूमिः मैन्दद्विविधयोरपि विवस्वतस्तनूजस्य हरेश्च कुशपर्वणः। वृक्षस्य केतुमालस्य मम चैव गतिर्भवेत् समीक्ष्य च महाबाहु राघवस्य पराक्रमं लक्ष्मणस्य च विक्रान्तम् अभवत् प्रीतिमान् कपिः। तां रत्नवसनोपेतां गोष्ठागारावतंसकां यन्त्रागारस्तनीमृद्धां प्रमदामिव भूषितां तां नष्टतिमिरां दीपैः भास्वरैश्च महागृहैः नगरीं राक्षसेन्द्रस्य ददर्श स महाकपिः। अथ सा हरिशार्दूलं प्रविशन्तं महाबलं नगरी स्वेन रूपेण ददर्श पवनात्मजं
सा तं हरिवरं दृष्ट्वा लङ्का रावणपालिता स्वयमेवोत्थिता तत्र विकृताननदर्शना पुरस्तात् कपिवर्यस्य वायुसूनोरतिष्ठत मुञ्चमाना महानादम् अब्रवीत् पवनात्मजम् कस्त्वं केन च कार्येन इह प्राप्तो वनालया कथयस्वेकयत्तत्त्वं यावत् प्राणाधरन्ति ते न शक्या खल्वियं लङ्का प्रवेष्टुं वानरत्वया रक्षिता रावणबलैः अभिगुप्ता समन्ततः अथ तामब्रवीद्वीरः हनुमान् अग्रतस्थितां कथयिष्यामि ते तत्त्वं यन्मां त्वं परिपृच्छसि का त्वं विरूपनयना पुरद्वारेऽवतिष्ठसे किमर्थं चापि मां रुद्ध्वा निर्भत्सयसि दारुणा हनूमद्वचनं श्रुत्वा लङ्का सा कामरूपिणी उवाच वचनं क्रुद्धा परुषं पवनात्मजम् अहं राक्षसराजस्य रावणस्य महात्मनः आज्ञा प्रतीक्षा दुर्धर्षा रक्षामि नगरीमिमां न शक्या मामवज्ञाय प्रवेष्टुं नगरी त्वया अद्य प्राणैः परित्यक्तः स्वप्स्यसे निहतो मया अहं हि नगरी लङ्का स्वयमेव प्लवङ्गमा सर्वतः परिरक्षामि ह्येतत्ते कथितं मया लङ्काया वचनं श्रुत्वा हनूमान् मारुतात्मजः यत्नवान् स हरिश्रेष्ठः स्थितः शैल इवापरः सतां स्त्रीरूपविकृतां दृष्ट्वा वानरपुङ्गवः आबभाषेथ मेधावी सत्त्ववान् प्लवगर्षभः द्रक्ष्यामि नगरीं लङ्कां साट्टप्राकारतोरणाम् इत्यर्थमिह सम्प्राप्तः परं कौतूहलं हि मे वनानि उपवनानीह लङ्कायाः काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागमनं हि मे तस्य तद्वचनं श्रुत्वा लङ्का सा कामरूपिणी भूय एव पुनर्वाक्यं बभाषे परुषाक्षरम् माम् अनिर्जित्य दुर्बुद्धे राक्षसेश्वरपालिता न शक्यमद्य ते द्रष्टुं पुरीयं वानराधमा ततः स हरिशार्दूलः तामुवाच निशाचरीं दृष्ट्वा पुरीमिमां भद्रे पुनर्यास्ये यथा गतं ततः कृत्वा महानादं सा वै लङ्का भयावहं तलेन वानरश्रेष्ठं ताडयामास वेगिता ततः स कपिशार्दूलः लङ्कया ताडितो भृशं ननाद सुमहानादं वीर्यवान् पवनात्मजः हतः संवर्तयामास वामहस्तस्य सोऽङ्गुलीः मुष्टिना अभिजघानैनां हनूमान् क्रोधमूर्च्छितः स्त्रीचेति मन्यमानेन नातिक्रोधः स्वयं कृतः सा तु तेन प्रहारेण विह्वलाङ्गी निशाचरी पपात सहसा भूमौ विकृताननदर्शना ततस्तु हनुमान् प्राज्ञः तां दृष्ट्वा विनिपातितां कृपां चकार तेजस्वी मन्यमानः स्त्रियं तु तां ततो विभृशसंविघ्ना लङ्का सा गद्गदाक्षरम् उवाचा गर्वितं वाक्यं
हनूमन्तं प्लवङ्गमं प्रसीद सुमहाबाहो त्रायस्व हरिसत्तमा समये सौम्य तिष्ठन्ति सत्त्ववन्तो महाबलाः अहं तु नगरी लङ्का स्वयमेव प्लवङ्गमा निर्जिताहं त्वया वीर विक्रमेण महाबला इदं च तथ्यं शृणु वै ब्रुवत्या मे हरीश्वरा स्वयंभुवा पुरा दत्तं वरदानं यथा मम यदा त्वां वानरः कश्चित् विक्रमाद्वशमानयेत् तदा त्वया हि विज्ञेयं रक्षसां भयमागतं स हि मे समयः सौम्य प्राप्तोऽद्य तव दर्शनात् स्वयंभुविहितः सत्यः न तस्यास्ति व्यतिक्रमः सीतानिमित्तं राज्ञस्तु रावणस्य दुरात्मनः रक्षसां चैव सर्वेषां विनाशः समुपस्थितः तत्प्रविश्य हरिश्रेष्ठा पुरीं रावणपालितां विधत्स्व सर्वकार्याणि यानि यानीह वाञ्छसि प्रविश्य शापोपहतां हरीश्वरा पुरीं शुभां राक्षसमुख्यपालितां दिदृक्षया त्वं जनकात्मजां सतीं विमार्ग सर्वत्र गतो यथा सुखम् श्रीहरये नमः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां सुन्दरकाण्डे लङ्काधिदेवता विजयो नाम तृतीयः सर्गः। जानकीकान्तस्मरणं जय जय राम राम। सद्गुरु विठलदास महाराज की जय। आंजनेय मूर्ति की जय।